Namaste everyone. So this interview with my student Deepti Hariharan is going to be wonderful because she not just completed my level 1 and level 2 course, but she also went ahead to do MA in Sanskritam in MIT IIKS, which is the university I would recommend anyone to, if they are interested in going ahead in studying the Shastras deeper. If that is what you're looking for, then I would suggest to choose MIT IIKS. And she went ahead and she is going to complete her MA in Sanskritam in MIT IIKS. I too have done MSc in Vedic Sciences in that institute, and I would say it is one of the best. The acharyas there are just wonderful. Though I knew Sanskritam, though I had done MA in Sanskrit, I didn't know how to approach the Shastras. Only after doing MSc in Vedic Sciences from MIT IIKS, I learned how to approach the Shastras. And I'm so happy that my student not just stopped with my level 2 course but went ahead to do MA in Sanskritam, that too from such a wonderful institute. And she is also doing a project work on Jyotisha. So this conversation will be very different from the previous ones. And she is very fluent in Sanskritam also. So as usual, I will give subtitles in English. Please do watch and also encourage my student Deepti through your likes and comments. I'm starting the next batch of online Sanskrit classes, the beginners class, the level 1 class Prarambhaha from March 19th, and another batch, which is the weekend batch, starts from March 22nd. I'm also starting the level 2 class from March 20th. So if you are interested, then you will find the links in the description and also in the pinned comments. You will find all the details in this link, and you can also enroll through this link. If you find any difficulty in enrollment, then please feel free to reach out to me on WhatsApp and also on my email ID. I have given that also in the description and in the pinned comments. Namaste, Deepti. नमस्ते महोदय, कथम् अस्ति? अहं कुशलिनी, भवती कथम् अस्ति? अहमपि कुशलिनी अस्मि। बहु दिनानाम् अनन्तरं भवतीं पश्यन्ती अस्मि। आम्। MA अध्ययनं कथं प्रचलति? आम्, सम्यक् एव। किञ्चित् कठिनम् अस्ति, परन्तु बहु रुचिकरम् अस्ति। कः आचार्यः पाठयति इदानीं? धनञ्जयः इति। ओ, अद्भुतः आचार्यः। आम्, वेद 4 इति अस्ति। ओ, अथर्वणवेद। ओ एवं वा? उत्तमं टापिक् अस्ति, बहु रोचकं भवति इति चिन्तयामि। आम् आम्। अस्तु, तर्हि आरम्भं करवा वा? निश्चयेन। नमः सर्वेभ्यः। अद्य मया सह दीप्ति हरिहरन् अस्ति। सा कतिचन वर्षेभ्यः पूर्वं मम कक्षायां पठितवती, लेवल् 1 लेवल् 2 द्वयमपि कृत्वा। सा इदानीं MA संस्कृतं करोति MIT IIKS मध्ये। MIT IIKS अत्युत्तमा संस्था अस्ति, तत्र अहं MSc वेदिक् सैन्स् पठितवती। मम बहु सन्तोषः अस्ति दीप्ति तत्र MA पठति इति। इदानीं दीप्त्या सह अहं संस्कृतेन सम्भाषणं करोमि। भवत्याः स्वपरिचयं कृपया करोतु। मम नाम दीप्तिः। अहं वस्तुतः चेन्नैनगरात् अस्मि। इदानीं तु फ्रान्स् देशे टुलूस् इति नगरे वसामि। अहम् इदानीं कार्यम् अन्वेषणम् अस्मि अत्र। आगस्ट् मध्ये एवम् अत्र आगतवती। जर्मनी देशे अहं भौतिकशास्त्रे MSc कृतवती। तदनन्तरं PhD अपि आरम्भं कृतवती, परन्तु बहु सम्यक् नास्ति इति IT क्षेत्रे अहं कार्यम् आरम्भितवती। तद् किञ्चित् समयम् अहं बेङ्गलूरुनगरे अवसम् मातृपितृणा सह। इदानीं विवाहम् अभवत् इति अत्र फ्रान्स् देशम् आगतवती। इदानीं तु फ्रेञ्च् पठन् अस्मि, कार्यमपि अन्वेषणं कुर्वन्ती अस्मि। अभिनन्दनानि दीप्ति, विवाहः अभवत् इति। धन्यवादः।
अहं संस्कृते 2020 मध्ये भवत्याः कक्षा स्वीकृतवती। इदानीम् MA कुर्वन्ती अस्मि MIT IIKS इति संस्थापने। इदानीम् अन्तिमवर्षे अस्ति खलु आम् एतस्मिन् वर्षे समाप्यते भवत्या? आम् आम् मे मध्ये समापयामि। हा, अत्युत्तमम्। कथं भवती संस्कृतभाषायाम् आसक्तिः आगता? मम तु बाल्यात् एवं बहु रुचिः आसीत् मम। गृहे पूजा भवन्ति, श्लोकान् बहु पठन्ति, तदा अहम् अर्थं किम् अस्ति इति ज्ञातुं बहु अहं पृच्छामि अपि, परन्तु कोऽपि न जानन्ति। तदा जानन्ति अथवा समयं न भवति, बहु किम् ambiguous इति ये उत्तराः दास्यन्ते तत् बहु ambiguous भवति। अहं चिन्तितवती मया एव ज्ञातव्यं किम् अस्ति, किम् अर्थः अस्ति, प्रयोजनम् अस्ति इति। ततः अहं चिन्तितवती संस्कृतं पठनीयमेव। अनुवादः बहु सम्यक् न भवति सर्वदा। आम्, समीचीनं, सत्यं। सर्वेपि संस्कृतं पठन्ति चेत् बहु विषयान् ज्ञातुं शक्नुवन्ति, यतः अस्माकं देशे तु सर्वासु पूजासु अथवा होम किमपि स्वीकरोतु, अस्माकम् इदानीं विवाहः तादृशसमारम्भेषु अपि संस्कृतस्य उपयोगः अत्यधिकः अस्ति। आम् केऽपि अर्थं न जानन्ति, परन्तु एवमेव तूष्णीम् अन्धतया सर्वं वयं कुर्वन्तः स्मः। आम् दुःखस्य विषयः। सर्वे संस्कृतं जानन्ति चेत्, ज्ञात्वा कुर्वन्ति चेत् बहु सम्यक् भवति। आम् सो अतः एवम् आसक्तिः आसीत् भवत्याः, अर्थः ज्ञातव्यः तत्सर्वम्। अनन्तरं संस्कृतं शिक्षणीयमेव इति भवती किमर्थं तत् स्वीकृतवती पठनं? तदेव बहु वदन्ति, यथा शास्त्रविषये रसायनशास्त्र भवतु अथवा मेडिकल् विषये अत्र अस्ति एतदस्ति इति वदन्ति, परन्तु कोऽपि सत्यं न जानन्ति, किम् एक्साक्ट्लि किम् अस्ति इति न जानन्ति। ततः अहं चिन्तितवती एतद् ज्ञातुं संस्कृतं पठनीयमेव। अनुवादेन एव अथवा फेस्बुक् मध्ये ये आगच्छन्ति तद् समीचीनं न भवति। स्वयमेव ज्ञातुं तु संस्कृतं बहु आवश्यकं। श्लोकान् अपि बहु बहु उत्तमाः, बहु सुन्दराः श्लोकाः भवन्ति। तत् सर्वम् अवगन्तुं संस्कृतं ज्ञातव्यम् इति अहम् आरम्भितवती। अत्युत्तमम्। संस्कृतं शिक्षित्वा किं किं प्रयोजनं भवती प्राप्तवती? अहं प्रथमं तु बहु तृप्तिः भवति एतत् सर्वं पठित्वा। शास्त्राणि किञ्चित् किञ्चित् भाष्येन सह अहम् इदानीं स्वयमेव पठितुं शक्नोमि, बहु अवगन्तुं शक्नोमि। तथा श्लोकानाम् अर्थम् अवगच्छामि। पूजायां यद् भवति तदेव तत्समये एव अहम् अवगच्छामि किं वदन्ति इति, किं मन्त्राः किं वदन्ति, कुत्र भवति मन्त्राः, किमर्थं तस्य प्रयोजनं किम् अस्ति इति अहम् अवगच्छामि। तद् बहु तृप्तिः ददाति मम। अत्यद्भुतम्। आम्। अनन्तरं मम कक्षायाः विषये भवती कथं ज्ञातवती? अहं प्रायः फेस्बुक् मध्ये भवत्याः विज्ञापनं दृष्टवती 2020 मध्ये इति चिन्तयामि। तद् दृष्ट्वा अहं काण्टाक्ट् कृत्वा मम सौभाग्यं भवत्सदृशी छात्रा मह्यं लब्धा इति। सौभाग्यं तु मम एव। धन्यवादः। प्रारम्भकक्षा पूर्वम् अहं प्रारम्भः इति नाम न स्थापितवती। भवती यदा पठितवती लेवेल् 1 इति अहं तथा एव स्थापितवती। इदानीं लेवेल् 1 कृते एव प्रारम्भः इति अहं नाम दत्तवती अस्मि। प्रारम्भकक्षायाः अनुभवः कथम् आसीत् भवत्यै? मम बहु उत्तमम् आसीत्। मम सहपाठिनः तेषां सह भवत्याः सह किञ्चित् किञ्चित् वक्तुम् अहं शिक्षितवती। बहु इदानीम् अहं यदा कोऽपि वदति अहं बहु उत्तमेन अवगच्छामि, वक्तुमपि शक्नोमि इदानीं। बहु
फन् अपि आसीत् बहु अहं बहु शिक्षितवती तस्य पूर्वम् अहम् अनुवादं दृष्ट्वा एवं किञ्चित् किञ्चित् अवगच्छामि अथवा कण्ठस्थी तु कृतवती सर्वं रामशब्दं भवतु सर्वं परन्तु कदा तस्य उपयोगं भवति कुत्र न भवति एतत् सर्वम् अहं न ज्ञातवती तदानीम् इदानीं भवत्याः कक्षायाः अनन्तरम् अहं तत्सर्वम् अवगच्छामि वक्तुमपि किञ्चित् शक्नोमि बहु बहु उत्तमम् अस्ति तद् अत्युत्तमं मम बहु सन्तोषः कक्षां समाप्य प्रारम्भकक्षां भवती लेवेल् 2 अपि कृतवती खलु आम् एतत् कक्षाः समाप्य भवत्याः संस्कृतभाषायाः कौशलं कं स्तरं प्राप्तवत् कौशलं बहु बहु अवर्धत् मम कौशलम् अहं किञ्चित् किञ्चित् सुलभान् श्लोकान् ये सन्ति यथा रामायणमपि पठितवती स्वयमेव तत् भवत्याः कक्षायाः अनन्तरम् एवं शक्तं मया किञ्चित् श्लोकानाम् अर्थः भाष्यं दृष्ट्वा तस्य किञ्चित् अर्थः अहम् अवगच्छामि वक्तुं शक्नोमि तद् बहु कौशलं मम अवर्धत अनन्तरम् MA इदानीम् MIT संस्थायां भवती MA करोति तत्र तु सर्वाः कक्षाः संस्कृतमाध्यमेन एव भवन्ति आम् सर्वे आचार्याः संस्कृतेन एव वदन्ति अतः तत्र भवत्यै उपयोगः अभवत् इति अहं चिन्तयामि आम् बहु BSc लेवल् BA लेवल् वत् आसीत् भवत्याः कक्षा द्वयोपि मम बहु सन्तोषः अस्ति मम छात्राः प्रायः ते केवलं संस्कृतं शिक्षित्वा श्लोकानाम् अर्थं ज्ञातुम् इच्छन्ति परन्तु अहं चिन्तयामि भवती एव MA अपि कर्तुं गतवती इति यतः मम छात्राः प्रायः ते प्रोफेशनल्स् तेषाम् अन्य कार्याणि भवन्ति इत्युक्ते तेषां वृत्तिः अन्या भवति संस्कृतक्षेत्रे ते तदेव तेषां वृत्तिः इति न भवति भवती अस्ति वरुण् महोदयः अपि MA इदा MIT IIKS विषये अपि किञ्चित् वदामः मम बहु प्रेष्ठा संस्था तत्रत्य आचार्याः अत्युत्तमाः तत्र कथमस्ति MA शिक्षणं बहु उत्तमम् अस्ति तत्र MA अपि अस्ति MA संस्कृतं MSc वेदिक सैन्स् इत्यपि अस्ति अहं चिन्तयामि MSc वेदिक सैन्स् अहं न जानामि परन्तु MA संस्कृतं पूर्णं संस्कृते एवं संस्कृतमाध्यमेन एवं शिक्षयन्ति मम फोकस् वेदिक मार्गेण अस्ति सर्वे एलेक्टिव्स् अहं वेदिक एलेक्टिव्स् स्वीकृतवती वेदिक अपि च ज्योतिष एलेक्टिव् तद् बहु उत्तमम् अस्ति अन्य अपि अस्ति साहित्य मीमांसा न्याय सर्वम् अस्ति पूर्णम् अस्माकं पुरातनशास्त्रस्य पूर्णं ते बेसिक्स् पूर्णं शिक्षयन्ति तदनन्तरं स्पेशलैसेशन् अपि कर्तुं शक्यते तत्र एलेक्टिव् कस्मिन् वर्षे द्वितीयवर्षे स्वीकृतवती वा अथवा प्रथमवर्षं सर्वेभ्यः समानम् आम् समानम् इदानीं प्रोजेक्ट् अपि अस्ति अन्तिम सेमेस्टर् मध्ये अहं ज्योतिषविषये करोमि केचन न्याय अथवा साहित्यविषये अपि कुर्वन्ति भवती ज्योतिष्यविषये करोति वा आम् ओ वेदाङ्गज्योतिषविषये ओ अद्भुतम् अहम् MSc वेदिक सैन्स् तत्र कृतवती परन्तु बहु वर्षाणि अभवन् प्रायः 3 वर्षाणि अभवन् समाप्य परन्तु मम तु बहु अहम् इच्छामि तां संस्थाम् अहम् MA अन्यत्र कृतवती KSOU कर्णाटका स्टेट् ओपन् यूनिवर्सिटी मध्ये परन्तु अत्रत्य आचार्यान् दृष्ट्वा तेषां ज्ञानं दृष्ट्वा पुनरपि अत्र MA करोमि इति मम मनसि आशा अस्ति यदा समयः भवति अहं निश्चयेन करोमि सर्वे आचार्याः बहु ज्ञानिनः सन्ति गुरुकुले एवं पठित्वा पूर्णं PhD अपि कृतवन्तः आम् मम कृते वैष्णवी महोदया पाठितवती सापि बहु
उत्तमा आचार्या, मम बहु प्रेष्ठा आचार्या अस्ति। सा भवत्यैपि पाठयति वा? न, मम वेदस्य कृते दयानन्द आचार्य इति अस्ति। ज्योतिषे न, वेदस्य धनञ्जय आचार्यः, ज्योतिषस्य दयानन्द आचार्यः, बहु व्याकरणस्य कृते तिलक राव् इति आचार्यः। अत्युत्तमः आचार्यः। आम्, धनञ्जय आचार्यः अपि बहु ज्ञानी अस्ति। आम् अनन्तरं बहु मैत्र्या अपि भवति। कदापि सन्देहः अस्ति चेत् मम कृते वाट्सप् मध्ये प्रष्टुं शक्नुवन्ति इति बहु सः तथा भवति। सर्वे आम् आचार्याः तथा एव। बहु ज्ञानी अपि धनञ्जय आचार्य, तस्य तु अहं चिन्तयामि बहुषु विषयेषु ज्ञानमस्ति। वेदान्ते अपि सः निपुणः, आम् वेदान्ते न्याये अपि। व्याकरणे अपि, आम् पाणिनीयव्याकरणे अष्टाध्यायीमपि सः बहु अधीतवान् अस्ति। आम् आम् सः उपन्यासमपि करोति इति चिन्तयामि आमाम्। कन्नडभाषायाम्। इदानीम् एतत् MA अपि भवती कृतवती। इदानीम् अग्रे एतत् सर्वं ज्ञानं प्राप्य भवती किमपि कर्तुं चिन्तितवती अस्ति वा एतस्मिन् क्षेत्रे? अहम् इच्छामि PhD वा रिसर्च् किमपि कर्तुम्। इदानीं न जानामि, किञ्चित् ब्रेक् स्वीकर्तुम् इच्छामि। तदनन्तरं प्रायः अग्रिमवर्षे किमपि कर्तुम् इच्छामि अहं, चिन्तनीयं मया। एतत् इत्युक्ते ज्योतिषशास्त्रे अथवा वेदे वा किमपि आम् PhD कर्तुम् इच्छति? आम् भवती कथमपि भौतिकशास्त्रं पठितवती, अतः संस्कृतं भौतिकम् एतत् संयोज्य किमपि कर्तुमपि? आम् इदानीमपि मम प्रोजेक्ट् वेदाङ्गविषये अस्ति, वेदाङ्गज्योतिषे कास्मालजि विषये एवमस्ति। ओ पुरातनकाले गार्गीयज्योतिषे कथं ते ग्रहाः ताराः सर्वं दृष्टवन्तः, तस्य ऑब्जर्वेशनल तत् सर्वम् ऑब्जर्वेशनल अस्ति। किमपि थियरी एवं न, प्रैक्टिकली अपि ऑब्जर्व कृत्वा कथम् अस्ति इति लिखितवान् अस्ति। तदेव मम प्रोजेक्ट् अस्ति। गार्गीयज्योतिषम् इत्युक्ते किम्? गर्गः आसीत्, वृद्धगर्गः इति, प्रायः 1600 BC मध्ये तदा लिखितवान्। तस्य मैनुस्क्रिप्ट् सर्वं रचित्वा एषः RN अय्यङ्गार् इति महोदयः अस्ति, बेङ्गलूरु नगरे एवं। सः एकः पुस्तकं इदानीं 2-3 प्रायः 3 मासाः पूर्वमेवम् आगतं पुस्तकं, महासलिलम् इति। एतद् अत्र अस्ति, महासलिलं दृश्यते वा? आम्। ओ, एतत् महासलिलं, सलिलं तु जलं खलु? अत्र सलिलस्य अर्थः डार्क् मैटर् इति अस्ति, फ्लूइड्। आम्, सृष्टेः पूर्वं यद् आसीत् तत् तस्य संज्ञावाचकशब्दम् अस्ति तत्। ओ, एतत् पुस्तकं टेक्स्ट् बुक् रीत्या अस्ति वा भवती, अथवा स्वयं पठति? अहं क्रीतवती। ओ, अत्युत्तमम् अस्ति। परन्तु एतत् गार्गीयज्योतिषे तत् सलिलं तत् स्वीकृत्य अस्ति वा, अथवा ग्रहान् अपि ते स्वीकुर्वन्ति वा? अत्र तु पूर्वं कथं तत्समये नक्षत्राः कथं सन्ति, ग्रहाः कथं सन्ति, तत्सर्वम् अस्ति। प्रेडिक्शन्स् नास्ति, होराशास्त्रं नास्ति अत्र। ऑब्जर्वेशनली कथं तदा 1600-1300 BC मध्ये कथम् आसीत् इति लिखितवान्। इदानीं यथा ग्रहाः नक्षत्राणि सन्ति तस्मात् भिन्नम् आसीत् वा तत्? आम्, प्रिसिशन् भवति खलु। अर्त् अपि किञ्चित् टिल्ट् अभवत्, तत् राशिचक्रमपि किञ्चित् टिल्ट् अभवत्। तथा तत्समये ध्रुवनक्षत्रं पोल् स्टार् आसीत्, परन्तु इदानीम् अन्य पोल् स्टार् अस्ति। ओ, एवं। ओ, परन्तु तत् किञ्चित् एतत् परिवर्तनम् अभवत् इति अहं कथं जानामि इत्युक्ते, इदानीं वयं मकरसङ्क्रमणं January 14 तत्समये किमपि वयम् आचरामः, परन्तु ततः पूर्वमेव भवति इति मन्ये तत्। December 21 इति वदन्ति, सोल्स्टिस् समये। अत्र अस्मिन् समये यदा गर्गः लिखितवान् तत्समये तु मघा इति, तत्समये दक्षिणायनम् आरभ्यते। इदानीं प्रायः पूर्वफाल्गुनी मध्ये आरभ्यते।
ओ दक्षिणायनम् ओ एतद् न पोङ्गल् न। पोङ्गल् न पोङ्गल् उत्तरायणं वा? आम् आम् सो दक्षिणायनमपि तदेव सर्वमपि परिवर्तितं, आम् परन्तु वयं पूर्वतनमेव इदानीमपि आचरन्तः स्मः इति चिन्तयामि। आम् किञ्चित् तद् हम्म। परम्परया। हम्म। अन्यः एकः महोदयः अस्ति, तिरुपति यूनिवर्सिटि मध्ये सः ज्योतिषविद्वान् एव। तस्य एकं संस्कृते भाषणं श्रुत्वा अहम् एतत् ज्ञातवती। हम्म, एतत् सङ्क्रमणं तु पूर्वमेव भवति भवति। आम् इति। अहं चिन्तयामि भवत्या सह एकं ज्योतिषविषये एकं वयं किमपि स्वीकृत्य ज्योतिषविषये एकं वीडियो कर्तुं शक्नुमः। भवती तु निश्चयेन एतदेव अध्ययनं करोति खलु? निश्चयेन। बहु सम्यक् भवति। अम्, इदानीम् संस्कृत अध्ययनं बहवः कर्तुम् इच्छन्ति, केचन आरम्भं न कुर्वन्ति, केचन चिन्तयन्ति बहु कठिनम् अस्ति इति चिन्तयित्वा आरम्भमेव न कुर्वन्ति। हम्म। तादृशेभ्यः भवती किमपि वक्तुम् इच्छति वा? कठिनम् इति कदापि भवती अभासत वा संस्कृतं? संस्कृतं कठिनं नास्ति बहु। सर्वस्य एतद् लाजिकल् भाषा अस्ति। अन्यभाषासु ईदृशं लाजिक् न भवति। मैथमेटिकल् लाजिक् अस्ति संस्कृते। बहु बहु सरलं भाषा अस्ति। अध्ययनं किञ्चित् कठिनं भवति एव। गृहे कार्यं भवति, कार्यालयस्य कार्यं भवति, अन्य जीवने सर्वं भवति, परन्तु एतद् ईदृशम् अध्ययनं कृत्वा बहु सफलं भवति। एतद् बहु तृप्तिः लभ्यते। तस्मात् अस्माकं धर्मः अपि भवति अस्माकं शास्त्रं रक्षयितुम्। आङ्ग्लभाषायाम् अथवा अन्य कोऽपि भाषायां तद् सम्यक् अनुवादं कर्तुं न शक्यते। ततः निश्चयेन संस्कृतं पठनीयमेव। आम्, अन्यदेकं विषयं भवती उक्तवती खलु, भाष्यं पठित्वा इदानीं भवती अर्थं ज्ञातुं शक्नोति इति। भाष्यस्य महत्त्वं बहवः न जानन्ति। मम वीडियोस् सर्वे बहवः इच्छन्ति, बहु डेप्त् अस्ति इति सर्वं वदन्ति। अहं तदेव वदामि, तत्र रहस्यं किम् इत्युक्ते भाष्यं पठित्वा तदेव अहं वदामि इति। भाष्यस्य महत्त्वं भवत्याः अनुभवेन भवती वदतु भाष्यस्य महत्त्वस्य विषये। भाष्ये यदा किमपि बहु सरलं श्लोकः इति वयं चिन्तयामः, परन्तु यदा भाष्यं पठामः तस्मिन् कीदृशः अर्थाः भवन्ति इति ज्ञातुं शक्यते। यथा किमपि श्लोकः बहु सरलमेव भाषते, परन्तु भाष्ये वयं जानीमः कथं डिफ्रेण्ट् लेवल्स् आफ् मीनिङ्ग् इति भवति। बहु व्याकरणस्य विषये भवतु अथवा चरित्रस्य विषये अपि भाष्ये लिखन्ति। वेदः तु भाष्यस्य विना पठितुं न एव शक्यते। अन्ये अपि रामायणं सर्वं भाष्यसहितम् अहं पठितवती। बहु बहु सुन्दरं भवति। आम्। तदपि परम्परया आगताः भाष्यं लिखितवन्तः भवन्ति। अतः ते मूलकर्ता यः अस्ति तस्य शिष्यः एव लिखितवान् चेत् तत्र तु गभीरता अत्यधिकः भवति। बहु विषयान् वयं ज्ञातुं शक्नुमः भाष्ये। व्याकरणरीत्यापि ते एकैकं पदं स्वीकृत्य तस्य विश्लेषणं कृत्वा अन्वयम् अपि कुर्वन्ति। अति अद्भुतं भाष्यं। तस्य विना अस्माकं इण्टर्प्रिटेशन् सम्यक् न भवेत् सर्वदा। आम्। तत् सम्यक् इण्टर्प्रिटेशन्, समीचीनं इण्टर्प्रिटेशन् ज्ञातुं भाष्यं बहु आवश्यकम्। सत्यं। तदेव बहवः वदन्ति, इदानीम् एकं पदं स्वीकुर्मः चेत् संस्कृतस्य डिक्शनरी मध्ये तस्य अर्थं पश्यामः चेत् बहु अर्थाः लभ्यन्ते। कम् अर्थं स्वीकरणीयम् अस्मिन् सन्दर्भे इति न ज्ञायते इति। अतः भाष्यं पठामः चेत् सर्वं ज्ञायते। केचन संस्कृतस्य अध्ययनस्य आरम्भं कुर्वन्ति, परन्तु मध्ये एव स्थगयन्ति।
किम् अहम् अवगच्छामि मध्ये बहु विघ्नाः आगच्छेयुः जीवने बहु विषयाः प्रचलन्ति एव सर्वेषां जीवने भवती अपि यदा भवती छात्रा आसीत् तत्समये संस्कृतं पठितवती भवत्यै अपि परीक्षाः भवन्ति भवत्याः क्षेत्रे अपि अध्ययनं करणीयं भवति बहु विषयाः भवन्ति तथापि भवती समापितवती इदानीम् MA अपि करोति तदर्थं तु इतोपि अधिकः समयः आवश्यकः कथं भवती एतत् सर्वं समतोलनं इत्युक्ते सम्यक् रीत्या सर्वमपि निर्वहति किञ्चित् कठिनमेव तत्तु वदनीयं परन्तु इदानीं फ्रान्स् देशे अस्मि इति मम मध्यरात्रिसमये कक्षा भवति 2 रात्रि तद् किञ्चित् कठिनं परन्तु मेनेज् तु कर्तव्यमेव द्वे एव वर्षे एतद् भवति MA भवत्याः कक्षा अपि एकमेव वर्ष 3 वर्षाणि तु अत्र दातुं बहु जीवने बहु बहु कुर्मः परन्तु अत्र यत् तृप्तिः लभ्यते अथवा धर्मः भवति तद् अन्यत्र न भवेत् किञ्चित् प्रयत्नं कृत्वा यदि कुर्मः बहु उत्तमं भवति एकः आचार्यः उक्तवान् MA मध्ये प्रथमकक्षायां तस्मिन् काले अपि बहु यदा यागः कुर्वन्ति अथवा किमपि धर्मविषये वा फन् विषये वा किमपि कुर्वन्ति चेत् विघ्नाः तु बहु भवन्ति राक्षसाः भवन्ति किमपि परन्तु ते न स्थगयितवन्तः यागः भवतु किमपि तत्र ततः एवम् अस्माभिः अपि न स्थगनीयं किञ्चित् प्रयत्नं कृत्वा समापयामः चेत् बहु उत्तमम् आम् बहु सम्यक् उक्तं विघ्नाः तु सर्वस्मिन् काले भवत्येव केवलम् इदानीं सत्यवचनम् अन्ते भवती किमपि वक्तुम् इच्छति वा एतदेव जनाः संस्कृतं निश्चयेन पठेयुः अस्माकं चरित्रम् अस्माकं संस्कृतिः अत्रैव तस्मात् एव ज्ञायते सत्यम् अहं मम बहु आशा अस्ति भवती यतः भवती MIT मध्ये अपि पठितवती अस्ति संस्कृतज्ञानम् अपि उत्तमम् अस्ति अहं बहु आशां करोमि यत् भवती अस्माकं शास्त्रे भौतिक ज्ञानम् अथवा ज्योतिषशास्त्रं किमपि स्वीकृत्य तस्मात् यत् ज्ञानम् अस्ति तत् अस्मिन् काले जनेभ्यः यथा उपयोगाय भवति तथा किमपि भवती द्वारा भवतु एतस्मिन् प्रपञ्चे इति मम प्रार्थना अस्ति मम बहु आशा अपि अस्ति निश्चयेन अहमपि इच्छामि किमपि अहं चिन्तयामि भवती निश्चयेन कर्तुं शक्नोति भवती बहु बुद्धिमती अस्ति ज्ञानमपि अस्ति इदानीम् अनन्तरं MIT सदृश संस्थायाः आचार्याणाम् अपि सम्पर्कः अस्ति निश्चयेन भवती कर्तुं शक्नोति तथा भवतु इति मम प्रार्थना मम आशा सर्वदा भवत्या सह भवति धन्यवादः एतत् पाड्कास्ट् भवती आगतवती इति मम बहु सन्तोषः अभवत् बहु वर्षाणाम् अनन्तरं भवतीं दृष्ट्वा अपि मम बहु सन्तोषः अभवत् बहु धन्यवादाः अनन्तरं भवत्याः कार्यं सर्वं सफलं भवतु इति आशासे भवत्याः आशीर्वादं तु आवश्यकमेव सर्वदा निश्चयेन अत्र वयम् एतत् पाड्कास्ट् समापयामः